व्याख्या मुद्रां करसरसिजये पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुंडरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूया धनघमहिमा मानसे वागदीश कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति आमुख पटले संबद्धा समेपि विद्वांसः समेपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुख पटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् आभाषव्याख्याने। अन्याः साम्प्रतं तृतीयाध्यायस्य द्वितीयपादस्य सूत्राणां व्याख्यानं भाष्यदृष्ट्या प्रचलति। तत्रादौ प्रियवशे वदः खच् इति सूत्रस्य व्याख्यानं भवति। तत्रादौ काशिकाग्रन्थदृष्ट्या विचारः, अनन्तरं महाभाष्यदृष्ट्या विचारः भवति। अत्र प्रियवशे वदः खच् इति सूत्रस्य अर्थः काशिकाकारेण लिखितः वर्तते। प्रियवश इत्येतयोः कर्मणोः उपादयोः वदे धातुः खच् प्रत्ययो भवति। प्रियं वदति इति प्रियं वदः, वशं वदति इति वशं वदः, चकारः खच् ह्रस्वः इति विशेषणार्थः, खकारः मूवर्थः, प्रत्ययान्तकरणम् उत्तरार्थम्। तात्पर्यमस्ति यत् प्रिय इति कर्मणि उपपदे, वश इति कर्मणे चोपपदे वद धातुः खच् प्रत्ययः भवति कर्तर्यर्थे। यथा प्रियं वदति इति प्रियं वदः, अत्र प्रियपूर्वकं वद धातोः अनेन खच् प्रत्ययः। अरुद्विसन्तस्य इति सूत्रेण अत्र मुमागमे कार्यचक्रते सति एवं प्रियं वदः वशं वदः इति सिद्ध्यते। अत्र खच् इत्यत्र यः चकारः, सः चकारः खच् ह्रस्वः इत्यत्र सूत्रे खच् इत्यत्र चकारितसंज्ञकः ख इति विशेषणार्थम् अत्र चकारः अनुबन्धः कृतः वर्तते। खकारश्चानुबन्धः अत्र वर्तते अरुद्विजिषन्तस् इति सूत्रेण मुमागमविधानार्थं। स च थित् प्रत्यये परे एव कार्यं करोति। एवं प्रत्ययान्तकरणम् उत्तरार्थम्। अत्र प्रत्ययान्तकरणम् इति यद्वर्तते तत् उत्तरार्थं वर्तते। खच् प्रकरणे गवेः सुप्युपसङ्ख्यानम्, अर्थात् खच् प्रकरणे गमधातोः अपि सुप्युपदे सति खच् प्रत्ययः भवति। यथा मितं गच्छति इति मितङ्गमो हस्तिः, मितङ्गम हस्तिनि इति। विहायसो विह च, अत्र विहायसे उपपदे पि गमधातोः अत्र खच् प्रत्ययः भवति। अथ च विहायसः अत्र विह इति आदेशः भवति। तेन विहायसा गच्छति विहङ्गमः। खच्च डिद्वा वक्तव्यः, खच् इति प्रत्ययः भवति, स विकल्पेन डित् भवति। यदा डित् भवति तदा टि लोपः जायते। यथा विहायसा गच्छति इत्यत्रैव यदा यः ड प्रत्ययः विहितः, यः खच् प्रत्ययः विहितः, स खच् प्रत्ययः यदा डित् भवति अत्र डित्वा टेर्लोपः जायते, तेन विहगः इति विहङ्गः इति भवति। यदा च विद्वद्भावः न भवति तदा विहङ्गमः इत्येव रूपं भवति इति एतस्य वाचकस्य आशयः। डे च विहायसु विहादेशो वक्तव्यः, ड प्रत्यये परे विहायस् इति शब्दस्य स्थाने
विह इति आदेशो भवति यथा विहायसा गच्छति इति विहाय गः अत्र डौ प्रत्ययः भवति अथ च विहायसा विह इति आदेशो भवति वाचिकस्य आशा तो इत्थम् अत्र प्रियवशे बदः खच् इति सूत्रे काशिकाकारेण समेपि सामान्यपि वार्तिकानि अत्र कथितानि तेषां व्याख्यानम् अपि वर्तते भाष्यग्रन्थेपि एतानि एव वार्तिकानि समागतानि तेषामेव अत्र विचारः चेत् तत्र खज् प्रकरणे गमेषु सुसंख्याम् इति वार्तिकं खज् प्रकरणे गमधातोः सुपि उपपदे खच् प्रत्ययस्य विधानं करणीयं तेन मितङ्गमा हस्ति इति रूपं जायते अत्र खच् प्रत्ययस्य सत्त्वात् अत्र पुंस्ते मितङ्गमः इति भवति स्त्रीपुरुषं मितङ्गमा अर्थात् टाप् इति भवति विहायसो विह च विहायसा विह इत्ययम् आदेशः भवति खच्च खच् प्रत्ययोपि भवति विहङ्गमः खच्च डिद् वा खच् प्रत्ययः विकल्पेन डिद् भवति इति यदा तत्र न भवति अत्र डित्वं तदा विहङ्गमः इति यदा भवति तदा विहगः इति एव रूपद्वयमत्र सिद्ध्यति डेच विहायसु भी इत्ययमादेशः वक्तव्यः विहगः विहायस इत्यस्थाने भी इत्यादेशः तत्र देव डौ प्रत्यय परे तत्र नित्यः भवति तेन विहगः इति रूपं सिद्ध्यति यस्य विषये चर्चा पूर्वम् आगता अत्र अन्येष्वपि दृश्यते इति सूत्रेण डौ प्रत्ययस्य विधानं भवति अग्रे सूत्रं वर्तते अन्तात्यन्ताध्वदूरपारसर्वानन्ते शुद्धः अन्तशब्दे अत्यन्तशब्दे अध्वशब्दे दूरशब्दे एतेभ्यः एतेषु शब्देषु उपपदेषु सत्सु धातोः अत्र ड प्रत्ययस्य विधानं भवति ड प्रकरणे सर्वत्र एवम् एतस्य सूत्रस्य तात्पर्यं काशिकाकारः कथयति यत् संज्ञाविषये अन्त अत्यन्त अध्वन दूर पार सर्व अनंत एतेषु कर्मसु उपदेषु गमधातोः डौ प्रत्ययः भवति इति एतत् सूत्रस्य तात्पर्यं जायते तेन अत्र डौ प्रत्यये कते सति अन्तगः अत्यन्तगः अध्वगः दूरगः पारगः सर्वगः अनन्तगः डकारः टिलोपार्थः डकारः इति वर्तते यतोहि अत्र गमधातु तत्र धातुः अत्र डौ प्रत्ययः भवति एतेषु उपदेशेन अन्तः गच्छति इति अन्तगः अत्यन्तं गच्छति अन्तगः अद्वं गच्छति अद्वगः एवं दूरगः पारगः सर्वगः अनन्तगः एते सर्वे शब्दाः सिद्ध्यन्ति कथं डकारस्य टिलोपः एवम् अस्य सूत्रस्य प्रयोगाणां स्थितिः वर्तते अत्र डकारः टिलोपार्थः इति अभस्यापि अनुबन्धकरणसामर्थ्यात् लोपः भवति यद्यपि विभासंज्ञा न भवति विभासंज्ञा कप्रत्यावधि स्वादिषु सर्वनामस्थानभिन्नेषु अजादिषु यकारादिषु भवति पूर्वस्य अत्र एतस्य प्राप्तिर्नास्ति किन्तु अत्र एतस्य स्थितिः स्वीक्रियते इति अवश्यापि अनुबन्धकरणसामर्थ्यात् टिलोपः अग्रे तत्र विचारयामः
एवं अग्रे अत्र विचार्यते ड प्रकरणे सर्वत्र वन्नयोर उपसंख्या तथा ड प्रकरणे सर्वत्र शब्द सर्वत्र शब्दे पन्न शब्दे उपदेशति गव धातोत्र ड प्रत्यय होति तेन सर्वत्र गः पन्नगः इति रूपं भवति उरुसो लोपश्च उरुसा गच्छति इति उरः शब्दादपि पूर्वकात् गव धातोति ड प्रत्यय उरगः इति रूपं भवति सुदूरोरधिकरणे सु इति शब्द शब्दे दुर् इति शब्दे उपदेशति गवधातोरेव सुखेन गच्छति अस्विन् एवम् एतस्य तात्पर्यं समागतं वर्तते अग्रे तावत् मार्तिकं वर्तते उरसो लोपश्च पुरुषा गच्छति उर्गा एवं सुदूरो अधिकरणे सुखेन गच्छति अस्मिन् इति सगः दुखेन गच्छति इति यदा विग्रह क्रियते एवं एतस्य विचारः जायते अग्रे तत्र सुदूरो अधिकरणे इति सूत्रं सुखेन गच्छति अस्मिन् इति सुगः दुखेन गच्छति अस्मिन् इति दुर्गः निरो एवम् एतस्य तत्र सगः सुगः दुर्गः इति रूपद्वयम् अत्र सिद्ध्यतः तत् सिद्ध्यति निरोदेश निरित्युपर्वति इति उपसर्गात् अत्र गोधातोः एवम् अत्र कार्यं क्रियते अग्रे तत्र विचारः भवति निरोदेशे निरित्युपसर्गात् गमधातोः अत्र डापि डौ प्रत्याहतेन निर्गच्छति इति निर्गोदेशः अपर आहिति प्र इति तस्मात् एकं वार्तिकं प्रस्तौति काशिकाकारः ड प्रकरणे अन्येष्वपि दृश्यते ड प्रकरणे अन्येष्वपि दृश्यते अर्थात् अन्येभ्यः अन्येषु शब्देषु पदेषु सस्वपि तत्र अत्र ड प्रत्ययः भवति यथा स्त्र्यगारगः स्त्रियः अगारं गच्छति इति स्त्र्यगारगः एवं ग्रामं गच्छति ग्रामः गुरुकल्पं गच्छति गुरुकल्पगः एते सर्वे प्रयोगाः अपि अत्रैव सिद्ध्यन्ति इति प्रतिपादितवान् काशिकाकारः भाष्येऽपि एतानि तावत् वार्तिकानि अत्र व्याख्यानितानि सन्ति यथा ड प्रकरणे सर्वत्र पन्नयोः उपसंख्यानं ड प्रकरणे सर्वत्र पन्नयोः उपसंख्यानं कर्तव्यं तेन सर्वत्र गः पन्नगः इति रूपं सर्वत्रं गच्छति इति सर्वत्र गः एवमेव तत्र पन्नं गच्छति इति पन्नगः भवति अग्रे तावत् उच्यते ड प्रकरणे सर्वत्र पन्नयोरुपसंख्यानं ड प्रकरणे सर्वत्र पन्न इत्ययोः उपपदयोः सतोः गमधातुः अत्र ड प्रत्ययः तेन सर्वत्र गः पन्नगः रुसो लोपस्य इति वार्तिकं यद्यपि एतानि सर्वाणि वार्तिकानि तत्रैव व्याख्यातानि काश्यग्रन्थे एव किन्तु अधुना पुनः यतोहि भाष्ये तेषां विचारः करणीयः इति कृत्वा क्रियते पुरुषो लोपश्च उरुसः लोपश्च वक्तव्यः अर्थात् उरुसा गच्छति इति विग्रहे अत्र गम् धातोः उरुसा गच्छति इति विग्रहे अत्र उरुस इति कर्मणि उपपदे सति गम् धातुः अत्र ड प्रत्ययः भवति किन्तु अत्र उरुसः लोपः अर्थात् उरुसः अन्त्यस्य सकारस्य लोपः भवति तेन उर्गः इति भवति सुदूरोरधिकरणे सु इति पूर्वकात् दुर् इति पूर्वकात् तत्रापि गमधातोः ड प्रत्ययः कर्तर्भवति सुष्ठु गच्छति इति सुगः
दुखेन गच्छति दुर्गः या सुखेन गच्छति सुखा दुर्गेन गच्छति दुखेन गच्छति दुर्गः इति रूपद्वयं सिद्ध्यति अनेन वार्तिक विशेषण सुदूरो रधिकरण सुपूर्वकात् दुर्पूर्वकात् अधिकरण अर्थे गम धातु तो टॉप प्रत्यय होते हैं दुर्गः सुगः इति साधितौ अथ च निशो देशे डो वक्तव्य निर्गो देश तथा निश पदात गम धातो डो प्रत्यय भवति ते निर्गच्छति इति निर्गः देशः अग्रह कश्चन वदति ड प्रकरणे अन्येष्वपि दृश्यते ड प्रकरणे अन्येष्वपि ड प्रत्ययः भवति तत्र त्र्यमार्गाः अत्र उच्यते ड प्रकरणस्य दृश्यते इति ड प्रत्ययः भवति तेन स्त्र्यगारगः अश्नुते इति अत्र रूपं भवति अगारगः अगारं गच्छति इति अगारगः अत्र ड प्रत्ययः यावदन्नाय ग्रामगः ग्रामगः इति ग्रामगः इति ग्रामगः इति रूपं ध्वंसमते ध्वंसते गुरुतल्पगः अत्र ध्वंसः आचारध्वंसः एवं रूपेण अत्र एते प्रयोगाः अत्र दर्शिताः ध्वंसादि विषये अपि एवम् एतत् सूत्रस्य व्याख्यानं परिपूर्णतां गच्छति अग्रे तावत् सूत्रं वर्तते आशिषिघन आशिषिघन इति सूत्रस्य व्याख्यानं काश्याग्रन्थे कीदृशं वर्तते तावत् पश्यामः अत्र सूत्रे ड इति वर्तते अन्तात्यन्तात् भदूर पार सर्वानन्तेषु ड इति सूत्रात् ड इति वर्तते इति अते अत्र लिखितमस्ति अग्रे उच्यते आशिषि गम्यमानायां हन्त्रे धातोः कर्मणि उपदे ड प्रत्ययः भवति आशिषि एवं उच्यते आशिषि गम्यमानायां हन्ते धातोः कर्मणि उपदे ड प्रत्ययः भवति तिथिं बध्यात् तिमिहः इति अत्र रूपं भवति एवं शत्रुं बन्ध्यात् एवम् अत्र हनधातोः कर्मणि उत्पदे ड प्रत्ययः भवति तिथिं बध्यात् बध्यात् इति तिमिह एवं शत्रून् बध्यात् इति शत्रुः अत्र तिपूर्वकात् बध्यपूर्वकात् इह धातुभ्यः अपि एवम् अत्र विचारः एतस्यापि वर्तते तिमिं बध्यात् तिमिह शत्रुः इति रूपद्वयम् अत्र साधितम् आशिष इत्यर्थः किम् इत्युच्यते चेत् शत्रुघातः अत्र शत्रुः यः वर्तते सः तत्र न भवतु तथा वर्हति इति शत्रुः इत्येवः दत्तवान् अग्रे तावत् अत्र विचारः भवति आशिषि इति किम् आशिष कथनं कथं वर्तते तु शत्रुघातः इति उदाहरणं दत्तम् अत्र वर्तते अत्र वस्तुतः अत्र न भवति अपि तु अत्र भिन्नः प्रत्ययः वर्तते शत्रुघातः इत्यत्र एवम् अत्र शत्रुघातः इति प्रयोगः प्रतीतः यतो हि णी प्रत्ययः भवति णि प्रत्ययस्य सत्त्वात् अत्र हनस्वचूर्ण इति नकारस्थाने नकारः इति अथ च आत्वादिकाले कृते सति शत्रुघातः धारावाहिनो णन्तस्य अग्रे तावत् अत्र विचारः भवति धारा वाहनोऽणन्तस्य च टः संज्ञायां धारा इत्युपपदे आङ्पूर्वकात् हनधातोः अणप्रत्ययः भवति अन्तस्य च टकारादेशो भवति
ततो कदा भवति संज्ञाय संज्ञा यथा दारु आहन्ति इति दारवा घाटः अत्र दारु आ हन इति हन इति हकारस्य वट्भावः नकारस्य डकारः हन्तो स्वाधिकारे गतिष्ठा इति सर्ववाक्यम् चारौ वा आंकुरवाच्चर धातो अपि धातो अपि अण प्रत्यय भवति उपदेशति अन्तस्य अन्तस्य तस्य एवं अत्र वर्तते तेन अन्तस्य वा टकारादि संतष्टकारादि तेन दारवाघाटः चारवाघातः इति भवति दारवाघाटः चारवाघातः कर्मणि समिच कर्मणि पदे संपूर्वकात् धातोः अपि अण् प्रत्ययः भवति अन्तस्य वा टकारादेश अन्तस्य टकारादेश वर्णान्सहितः वर्णसंघातः वर्णसंघातः पद्यानि वर्णसम्भन्ति तत्र पदसंघातः पदसंघातः एवं रूपद्वयस्य सिद्धिः अत्र सूचिता वर्तते अधुना तावत् भाष्यदृष्ट्या विचार वर्तते तस्मिन् विषये ज्ञायते आशिषा इति सूत्रे भाष्यकार तत्र वार्तिकं प्रस्तौति दारावाहनोऽणन्त्यस्य च टः संज्ञायां दारौ उपपदे आङ्पूर्वकात् हन्धातोः अण् वक्तव्यः अन्त्यस्य च टकारः वक्तव्यः तेन दारवाघाटस्ते वनस्पतीनाम् इत्यादि प्रयोगः सिद्धः चारौ उपपदे आङ्पूर्वा हन्तेः अणवक्तव्यः अर्थात् आङ्पूर्वकाच्चर धातोः अत्र अण् प्रत्ययः भवति अन्तस्य च वा तो एवम् अत्र दारा उपदे आङ्पूर्वकं धातोः अत्र अण् प्रत्ययः भवति अन्तस्य टकारादेशः भवति दारवाघाटस्य वनस्पतीनाम् इति सिद्ध्यति चारौ उपपदे आङ्पूर्वकात् हन्तेः अणवक्तव्यः अत्र चारु इति उपपदे सति आङ्पूर्वकात् हन् धातोः यदा अण् प्रत्ययः भवति आदिवृद्धौ सत्याम् अत्र चार्वा घाटः इति रूपं वर्तते एवम् अत्र आङ्पूर्वकात् चर् धातोः विषयेपि अत्र विचारः सञ्जातः तेन चार्वाघाटः इति रूपं चार्वाघाटः चार्वाघाते सिद्ध्यति कर्मणि समिच कर्मणि उत्पदे सम्पूर्वकदहन् धातोः अपि तत्र एवं चारौ उत्पदे आङ्पूर्वकदहन्तधातोः अत्र अण् प्रत्ययः भवति अन्तस्य च टकारादेशः भवति तेन दार्वाघाटः दार्वाघातः इति रूपद्वयं सिद्ध्यति यदा टकारः तदा दार्वाघाटः यदा न हनः नकारस्य तकारादेशः तर्हि चार्वाघाटः इति एव रूपद्वयम् अत्र सिद्ध्यति एवं भाष्ये विचारः अग्रे सूत्रं भाष्ये विचाराय वर्तते जायापत्योष्टक् इति सूत्रं जायापत्योष्टक् इति सूत्रविषये तावत् अत्र लक्षणे जायापत्योष्टक् इति सूत्रे अत्र काशिकाकारः व्याख्याति जायापत्योः कर्मणोः उपदयोः हनधातोः कर्तरि टक् प्रत्ययः भवति तेन जायाघ्नः ब्राह्मणः पतिघ्नी वृषभी इति रूपद्वयम् अत्र सिद्ध्यति जायां हन्ति पतिं हन्ति इति विग्रहे अत्र अत्र किं भवति हनधातोः टक् प्रत्ययः भवति एतेषु उपदेशे तेन अत्र स्त्रीत्वपेक्षायां
जायघ्नः नहीं पुल्लिंगे जायघ्नः ब्राह्मणः स्त्रीलिंगे पतिग्नि वृषली इति रूपोऽस्ति अथवा लक्षणे द्योत्ये टक् प्रत्ययः अत्र विचारणीयः वर्तते अग्रे भाष्ये कीदृशः विचारः प्रावृच्यते कथमिदं विज्ञायते लक्षणे कर्तरि आहुषित लक्षणवैकर्त्तृ इति विचारः लक्षणे कर्तरि अत्र कार्यं भवति अथवा लक्षणवति कर्तरि कार्यं भवति एतस्मिन् प्रश्ने भाष्यकारः पुनः तत्र प्रतिप्रश्नं करोति किञ्च अतः उच्यते यदा विज्ञायते कर्म लक्षणे कर्तरि अत्र भवति तरी सिद्धं जायघ्नः तिलकालकः पतिग्ने पाणिरेखा तो जायघ्नः तिलकालकः पतिग्ने पाणिरेखा इति यत् कथनं वर्तते तत् न सोऽपि किन्तु इदं न सिद्ध्यति एतदपि विचारणीयं वर्तते तस्मिन् विग्रहे अग्रे तावत् अत्रोच्यते यत् सिद्ध तत्र इदं तु न सिद्ध्यति जायघ्नः ब्राह्मणः पतिघ्नि वृषणि इत्यस्य सिद्धिर्न स्यात् अथ विज्ञायते लक्षणवति कर्तरि अत्र कार्यं भवति तरी जायाघ्नः ब्राह्मणः पतिग्नि वृषणि इति सिद्ध्यति जायाघ्नः स्त्रीकालकः पतिग्नि पाणिरेखा इति सिद्ध्यति अग्रे तत्र विचारः भवति अस्तु तर्हि लक्षणे कर्तरि कार्यं भवति प्रश्नः भवति कथं जायघ्नः ब्राह्मणः पतिघ्नि वृषली इति कथम् अत्र रूपं सिद्ध्यति उच्यते अकारः मत्परथीय जायघ्नः अस्मिन् अस्ति सोऽयं जायाघ्नः पतिघ्नि वृषली इति न सिद्ध्यति तदा उच्यते अत्र अस्तु तर्हि लक्षणवति कर्तरि इत्येव अत्र अन्वयः क्रियते तदा पुनः प्रश्नः भवति तर्हि जायघ्नः तिलकालकः पतिग्नि पाणिरेखा इत्यस्य स्थितिः कथं स्यात् उच्यते अमनुष्यकर्तृके च इति सूत्रेण भविष्यति तदर्थम् एतत् सूत्रं न करणीयम् अग्रे तत्र अमनुष्यकर्तृके च इत्येव सूत्रं वर्तते एतत् सूत्रं कथयति यत् अमनुष्यकर्तृके वर्तमानात् हन् धातुः एवम् अत्र जायते विचारः अत्र एतस्मिन् विषये अग्रे तत्र तावत् अमनुष्यकर्तृके च इत्येव सूत्रं वर्तते यस्य विचारः भवति काशिकग्रन्थे अमनुष्यकर्तृके वर्तमानात् हन् धातुः कर्मणि उपदे टक् प्रत्ययः भवति जायाघ्नः तिलकालकः पतिग्नि पाणिरेखा अत्र अमनुष्यकर्तृकं कार्यं वर्तते पाणिरेखाम् आदाय एवम् अत्र कश्चन विचारः वर्तते अमनुष्यकर्तृके वर्तमानात् हन् धातोः कर्मणि उपदे टक् प्रत्ययः भवति इति सूत्रार्थः जायघ्नः तिलकालकः पतिघ्नि पाणिरेखा श्लेष्मन्तं मधु पित्तघ्नं घृतम् इति तत्र विचारः जातः अमनुष्यकर्तृके इत्यस्य कथनात् आकुघातः शुभ्रः तत्र आकुघातः शुभ्रः अत्र मनुष्यकर्तृकः ये कस्मान् न भवति चौरघातः अस्ति उच्यते कृत्य लुटो बहुलौ इति सूत्रात् अत्र अण् प्रत्यये कृते सति तादृशं स्वरूपम् इत्थं काशिकग्रन्थे विचारितम् अग्रे तावत् भाष्यग्रन्थः भाष्ये तावद्विचारः भवति
अप्राणिकर्तृक इति वक्तव्य। अप्राणिकर्तृके अमनुष्य कर्तृके नहीं, अप्राणिकर्तृके तेनापि प्राणिना कृतं चेत् तत्र एतस्य प्रवृत्तिर् न भवेत्। इह माभूत नगर घाता हस्ति, अत्र अप्राणिक कर्तृकः भवति, अप्राणी यत्र भवति मनुष्य तत्र नगरः इति हेतो अत्र कार्यं सिद्ध्यति। यदि अप्राणी कर्तृक इत्युक्ते शशग्नि शकुनि अत्र न प्राप्नोति, यतो हि अत्र तु प्राणकर्त्री वर्तते। अस्तु तर्हि अमनुष्यकर्तृके च इत्येव, मनुष्यकर्तृके च इति यत् यः अत्र विचारः सञ्जातः स एव वरीयान् इति उच्यते। प्रश्नः भवति तर्हि कथं नगरघातः इति न सिद्ध्यति, उच्यते प्रत्यलुटो बहुलम् इत्यनेनैव अत्र अणप्रत्ययः भविष्यति, अन्यस्य आवश्यकता न। एवम् अत्र सूत्रं वर्तते पाणिगताढगौ शिल्पिन, अर्थात् अत्र पाणिगताढग इत्येतौ शब्दौ निपातना सिद्धौ भवतः शिल्पिन कर्तरी। अत्र पाणि ताड इत्येतयोः कर्मणोः उपदयोः अनधातोः अत्र कर्तरी प्रत्ययः तो एवं सति अत्र अग्रे विचारः अत्र चलति यत् पाणि ताड इत्येतयोः उपदयोः हन धातोः अत्र कः प्रत्ययः भवति निपातनात्, क प्रत्यये परे हन धातोः टीलोपः भवति अथ च घत्वं भवति। तो एवं कृते पाणिघा ताडघ इति रूपं जायते शिल्पी इति किं पाणिघातः तुडघातः एवं चक्रेपि एवमेव वर्तते। एतेषु तादृशः अत्र स्वरूपविशेषः वर्तते। अग्रे तावत् एतस्य व्याख्यानविषये भाष्यकारः कथयति राजघ उपसंख्या, राजघ इत्यस्यापि ग्रहणमत्र करणीयं, राजानं हन्त इति राजघ इति रूपम् एतस्य भवति। इत्थं पृथक्तया कश्चन नूतनः विचारः भाष्यकारेण अत्र युक्तः वर्तते। अग्रे सूत्रं वर्तते आढ्य सुभग स्थूल पलित नग्नान्ध प्रियेषु चिवर्थे श्वच वौ क्रियाः करणे खिन् इति सूत्रमस्ति। एतस्य सूत्रस्य व्याख्यानं भाष्यकारः करोति यत् आढ्य सुभग स्थूल पलित नग्न अंध प्रिय एषु कर्मसु उपपदेषु सत्सु च्वर्थेषु अच्युवन्तेषु अत्र विद्यमानात् क्रीधातोः करणे अर्थे व्युत्पन्नो अयम् शब्दः वर्तते। अत्र करणे कारके क्रीधातोः अत्र क्युन प्रत्यय भवति, च्वे विकल्पेन विधानात् द्विधाश्चार्था, च्वे विकल्पेन विधानात् अत्र द्विविधाः अत्र च्वर्थाः च्व्यन्ताः अच्यन्त्याश्च भवन्ति। तत्र ये च्व्यन्ताः तेषां तत्र उदाहरणं वर्तते। एवम् अत्र द्विविधानेन द्विचुवेः विकल्पेन विधानेन द्विविधाः च्वर्थाः च्व्यन्ताः अच्यन्तश्च, द्विविधाच्यर्थः द्विविधाच्यर्थः भवति, एकः च्यन्तः अपरः अच्यन्तः। इत्थम् अत्र चरः अग्रे तावत् अत्रैव विचारितं वर्तते। पर्युदश्यन्ते अनढ्यम् आढ्यं कुर्वन्ति इति आढ्यङ्करणं सुभगकरणं स्थूलङ्करणं पारजितं पलितं करणम् एवं
तत्र नानपर्यन्त विद्यु तत्र एतस्य अर्थः भवति आढ्यङ्करणं सुभगङ्करणं स्थूलङ्करणं पतितङ्करणं एवं नग्नङ्करणम् अन्धकरणं प्रियङ्करणम् एतानि उदाहरणानि अत्र एतस्य दत्तानि सन्ति चर्थेषु किमित्यवस्याम् ऐढ्य आढ्यं तैलेन कुर्वन्ति अभ्यञ्जयन्ति अतः अत्र तादृश अर्थः नास्ति एवमेव तावत् एतस्मिन् स्थले अच्च इति किम् आढ्यी कुर्वन्ति अनेन इति यत्र दत्तं वर्तते अत्र प्रश्नः भवति ननु चक्षूणां क्यूना उक्ते लिटा भवितव्यं क्यूना मुक्ते लिटा भवितव्यं यत् क्यून् प्रत्ययं तत्र लिट् प्रत्ययः न च ल्युटा क्यूनश्च विशेष लुटिकरणे तत्र अभावदर्शनम् एवमेव शक्ति एवमेव अत्र तादृशः विचारः भवति अतः अत्रैव कार्यं क्रियते इति काशिककारणे तत्र प्रतिपादितं प्रश्नः भवति ननु च क्षुना मुक्ते ल्युटा भवितव्यं यदा कुतः क्षुन् न भवति तदा ल्युट् प्रत्ययः स्यात् उच्यते न च ल्युटः क्षुनश्च विशेषः ल्युट् क्षुन् इत्यत्र कश्चन विशेषः नास्ति किं तर्हि प्रतिषेधेन तत् प्रतिषेधस्य आवश्यकता उच्यते एवं तर्हि प्रतिषेधसामर्थ्यात् क्षुन् क्षुन् सति ल्युटपि न भवति यदा क्षुन् भवति तदा ल्युट् प्रत्ययः भवति तेन ल्युटः अपि अर्थतः प्रतिषेधः एवम् अत्र विचारः सञ्जातः अग्रे अत्र उच्यते भाष्यग्रन्थे तावत् च्युनि च्युय् प्रतिषेधानर्थक्यं ल्युट् क्षुनोरविशेषः च्युनि च्युय् प्रत्ययस्य प्रतिषेधानर्थकः कथम् अत्र ल्युट् वा स्यात् क्षुन् वा स्यात् तर्हि शब्दस्य यत् स्वरूपं सिद्धं तत्समानमेव भवति भिन्नं न भवति क्षुना मुक्ते ल्युटा भवेत् क्षुन् न भवति तदा ल्युट् प्रत्ययः भवति न चैवास्ति विशेषात् च्यन्ते उपग्रहे उपपदे क्षुन् वा ल्युटो च्यन्ते उपपदे च्यन्तशब्दः स्यात् अत्र उच्यते यत् क्षुना मुक्ते लुटा भवितव्यं नैचैवास्ति विशेषा क्षन्त उपपदे एवम् अत्र क्षुना मुक्ते लुटा भवितव्यं यदा क्षुन् प्रत्ययः न भवति तदा लुट् प्रत्ययः भवति न चैवास्ति विशेषः कश्चन विशेषः नास्ति च्यवन्ते उपपदे क्षुनो वा लुटो वा च्यन्ते उपपदे क्षुन् प्रत्ययो वा स्यात् लुटो वा स्यात् कश्चन विशेषः न भवति तदेव रूपं स एव स्वरः तदेव रूपं भवति स एव स्वरः भवति न तु स्वरे विशेषः न च तत्र स्वरूपे विशेषः अयमस्ति विशेषः तत्र भगवान् भाषितः ल्युटि सति ईकारेण भवितव्यं क्षुनि सति तद् न भवितव्यं यदा ल्युट् प्रत्ययः तदा ईकारः भवति यथा ङीप् भवति क्षुन् प्रत्ययः तदा न भवति क्षुन्यपि सति ईकारेण भवितव्यं क्षुन् प्रत्ययेपि अत्र ईकारः अर्थात् ङीप् भवति यथा सौनागाः पठन्ति नायस्नैकख्युस्तरुणा तरुणानाम् उसङ्ख्यानम् इति अत्र तरुण इत्यरुण कृते सति एवम् अग्रे तत्र विचारः भवति क्षुन्नपि स्त्रीकारं भवितव्यम् एवं हि सौनागाः पठन्ति नायस्नैकख्युस्तरुण तरुणानाम् उसङ्ख्यानम् अत्रापि कार्यं भवति अयं तर्हि विशेषः क्यूनिसति नित्यसमासस्ते निमित्तं क्यूनिसति नित्यसमासः भवति क्यूनिसति नित्यसमासः न भवति इति भेदः उभयोः वर्तते ल्युवपि सति भवितव्यं ल्युडपि ल्युट्यपि यति भवितव्यं गतिसमासोऽपि भवति नित्यसमासः गतिसमासः भवति नित्यसमासः चन्तं च गति संज्ञं भवति अग्रे उच्यते मुमर्थं तु मुमर्थं तर्हि प्रसिद्धः वक्तव्यः बन्धूनि सति मुमा भवितव्यं बन्धूनि सति अत्र इति भवति
दुष्यति न भवितव्य। अग्रे विचार भवति यत् मुमर्थमिति चेत् नाव्ययत्वात्, मुमर्थमिति मुमर्थम एतत् अयं प्रत्ययः भवति इति चेते तन्न किं कारणम् अव्ययत्वात्, अव्ययत्वात् अत्र तथा न भवति अनव्ययस्य तथा कथं भवतु। एवम् अत्र कार्यं भवति। अग्रे तावत् अत्रोच्यते मुमर्थमिति चेत् न व्यत्वात्, मुमर्थमिति चेत् तन्न किं कारणम् अव्यत्वात्, यतो हि एतत् अव्ययं वर्तते, अनव्ययस्य मुम् उच्यते, यत् अनव्ययं भवति तन्मु उच्यते, अत्र अव्ययं वर्तते न भवति। च्यन्तं च अव्ययसंज्ञा भवति, च्यन्त तस्य अव्ययसंज्ञा भवति। उत्तरार्थं तु, उत्तरार्थं तर्हि प्रतिषेधः वयं प्रतिषेधः स उत्तरार्थं वर्तते, अत्र एतस्य प्रयोजनं नास्ति। कर्तरि भुवा कृष्णोच् खोकयौ इति अच्यौ इत्येव आढ्यी भविता इति कारणे तस्य भवति। अग्रे तावत् विचारः भवति अथ इदानीम् अनेन ताच्छील्लिकः इष्णुच् विधीयते, सः अत्र कस्मान् न भवति, अत्र प्रश्नः भवति अथ यत्र मया कृतस्य तावत् कार्ये अत्र किं भवति उत्तरार्थं तर्हि पृच्छेदु कर्तरि भुवा कृष्णोच् खोकयौ अच्यौ इत्येव आढ्यी भविता इति भवति। अथ इदानीम् अनेन मुक्ति ताच्छील्लिकः इष्णुच् विधीयते, सः कस्मान् न भवति, रूढिशब्दप्रकारास्ताच्छील्लिकाः, ये ताच्छील्लिकाः ते रूढिशब्दप्रकाराः, न च रूढिशब्दाः गतिभिर्विशेषन्ते, ये रूढिशब्दाः सन्ति गतिभिः तेषां विशेष गतिः तेषां विशेषणं न भवतु अर्हति। न भवति देवदत्ता देवदत्तः प्रदेवदत्तः, देवदत्तः प्रदेवदत्तः यथा न भवति तथैव अत्रापि न भवति। इत्थम् अत्र विचारः अत्र जायते। अग्रेपि कश्चन विचारः भवति, तत्र विचार्यते। अग्रे सूत्रं भवति कर्तरिभुवा कृष्णुच् कृष्णुच् खोकयौ, एतस्मिन् विषये काशिकाग्रन्थे विचारः भवति यत् आढ्यादिषु पदेषु सस्सु च्यर्थेषु अच्यर्थेषु भूधातोः कर्तरि कारके कृष्णुच् प्रत्ययः, खुकय प्रत्ययः इत्येतौ प्रत्ययौ भवतः। तत्र अनाढ्यः आढ्यः भवति, आढ्यं भविष्णुः, आढ्यं भावुकः, आढ्यं शुभं विष्णुः, सुभगा शुभ शुभ गम्बा गम्भावुकः, एवं स्थूलभविष्णु स्थूलभावुकः, भवितं भविष्णु भवितभावुकः, तत् ननन्द अत्र अस्ति, एवम् अत्र स्थूलं विष्णु स्थूलं भावुकः, स्थूलं भविष्णु स्थूलं भावुकः, पलितं भविष्णु पलितभावुकः भावुकः, नग्नं भविष्णु नग्नभावुकः, अन्धं भविष्णु अन्धभावुकः। अत्र एतस्मिन् विषये अत्र एते अन्येपि प्रयोगाः अत्र दत्ताः वर्तन्ते, स्थूलं भविष्णुः स्थूलभावुकः, पलितं भविष्णुः पलितभावुकः, तत्र नग्नं भविष्णुः नग्नं भावुकः, अन्धं भविष्णुः अन्धं भावुकः, प्रियं भविष्णुः प्रियभावुकः, एवम् अत्र प्रयोगाः दत्ताः सन्ति, ये भवन्ति अत्र कृष्णुच् खोकयौ इति प्रयोगविषये। अत्र यः अत्र वर्तते करोत् कर्तरि इति चेत् करणे मा भूत् चर्थेषु इत्येव आढ्यो भविता भविता, अत्र अच्यौ इत्येव आढ्यी भविता, अत्र अत्र कार्यं न भवति किमपि तादृशम्। इत्थमत्र विचारः आगतः काशिकाग्रन्थे। भाष्यग्रन्थे तावत् किमर्थं कृष्णुस्
कृष्णोज्जिकारादि क्रियते, कृष्णोज इत्यत्र इकारादि कथम अत्र भवति, हाँ खुश नु रीति कथम न भवति, तत्र अयम अर्थः, तत्र स्वरार्थः चकारः न कर्तव्य, तो स्वरार्थः चकारः न कर्तव्य, केन इदानीम् इकारादित्वं क्रियते, इषणुच इकारादित्वं उदात्तत्वात् कृतं भुवः, भवति भवति रुदात्तः तस्योः उदात्तत्वात् इट भविष्यति, एवं समाहितं भाष्ये इदं तर्हि प्रयोजनं, खिदयं क्रियते, अत्र खित क्रियते, तत्र चर्पे कृते संदेह स्यात् किदवा खिदवा, अतः सह संदेह न भवेत् इति कृत्वा तथा कृतः वर्तते, संदेह मात्र वे तद्वत् सर्व संदेह छेदो उपतिष्ठते, व्याख्यां तो विशेष प्रत्यय संदेह लक्षणं हिदिति व्याख्या महा व्याख्यास्यामा एवं भाष्ये विचारः अतः आगतः, अग्रे तत्रैव भाष्ये अत्र विचारः भवति, यत नयस्तु स्वर सिद्ध्यर्थम इकारा दित्तो विष्णुचः इदं तर्हि प्रयोजनं, कृत्यो केष्णुच चार्वादयः इत्येष स्वरो यथास्य, अनेन सूत्रेण यस्वर विधानं पश्यति, इदं तर्हि इदं एतद प्रयोजन नास्ति प्रयोजनं, अयमपि इष्टि कृते षत्वेण ते च इष्णुज ए भवति, अत्रापि अयमपि दोषः यः वर्तते समस्या नास्ति इति कृत्वा अत्र उच्यते, एतदपि नास्ति प्रयोजनम् अयमपि इति कृते षत्वेण ते च इष्णुजे भविष्यति, अतः अत्रापि दोषः न वर्तते इत्थं समाहितम्, अग्रे तावत् भाष्यकारः स्वयमेव तस्य निरसनं करोति पूर्वतनस्य, न तत्र न सिद्ध्यति लक्षण प्रयुक्तस्य ग्रहणम्, अतः लक्षण प्रति पदोक्तस्य ग्रहणं भवति, अत्र इष्णुचिकारादित्वम् उदात्तत्वात् कृतं भुवः, नयस्तु स्वरसिद्ध्यर्थम् इकारादित्वम् इकारादित्वमिष्णुच, अत्र एतद्वार्तिकं पठितं भाष्यकारेण, इष्णुच इष्णुच इकारादित्वम् उदात्तत्वात् कृतं वर्तते, नयस्तु भुवः नयस्तु स्वसिद्ध्यर्थम् एवम् अत्र विचारः संजातः, अग्रे तावत् सूत्रं वर्तते, ऋत्तिक् दध्रिक् स्रग् दिगिष्णु गञ्च युज् कृञ् चाङ् च इति सूत्रं वर्तते, अत्रापि विचारः भवति एतस्मिन् सूत्रे, यत् ऋत्युगादयः पञ्च शब्दाः क्युन् प्रत्ययान्तः निपात्यन्ते, अपरे त्रयः धातवः निर्दिश्यन्ते, ऋतुशब्दे उपदे यजधातुः क्युन् प्रत्यये निपाते तेन ऋतौ यजति, ऋतुं वा यजति, ऋतुप्रयुक्तो वा यजति इति ऋत्तिक् कथ्यते, रूढिरेषा यथा कथञ्चित् अनुगन्तव्य, ध्रीषे किन् प्रत्यय दीर्गमनम् एवम् अन्तोदात्तत्वं च निपात्यते, धृष्णोति तद्रे एवं धृष्णोति तद्रिक् सृजेः अत्र कर्तरि क्युन् अमागमश्च निपात्यते सृजन्ति इति ताम् इति स्रक् दिशेः कर्मणि क्विन् निपाते दिशन्ति ताम् इति दिक् उत्पूर्वकात् स्निह क्विन् तेन वर्णान्त वर्णान्तप्रयोगः एवम् अत्र एतस्य उदाहरणानि अपि सर्वेषाम् उदाहरणानि अपि सर्वेषाम् अत्र दत्तं वर्तते, भाष्यग्रन्थः अत्र अल्पः एव वर्तते, दध्रिक् इति किं निपात्यते इति विषये अत्र उच्यते, धृषेर्द्विर्वचनम् अन्तोदात्तं च, धृषधातोः द्विवचनम् अन्तोदात्तं च एतत् निपात्मा भवति, तेन ऋत्तिक् इति रूपम् अत्र
सम्यक्तया अग्रे तावत् पुनः विचार भविष्यति। अधुना अद्य विरमते। सर्वेभ्यो नमः। जयतु संस्कृतं। जयतु भारतम्।